अथ शनिस्तोत्रम्। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मासदेहाय दीर्घमश्रुजटाय च नमो विशालनेत्राय शुष्काय भयाकृते नमः पुष्कलगात्राय स्थूलरूपिणे च वै पुनः नमो दीर्घाय शुष्काय कालद्रष्टाय ते नमः। नमस्ते कूटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कलाकरालिने नमस्ते सर्वभक्षाय बलिमुखाय ते नमः। सूर्यपुत्र नमस्तेस्तु भास्कराभयदायदः अधोद्रष्टे नमस्तेस्तु संवर्तकाय ते नमः। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुष्मते तुभ्यं काश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति च मूलतः। प्रसादं कुरु मे देव वरार्होऽस्यायुपात्रतः मया स्तुतः प्रसन्नास्यः सर्वसौभाग्यदायकः। इति शनिस्तोत्रं सम्पूर्णम्।